ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः तत्र इदं शब्दस्य अकच् इति प्रत्ययः यदा भवति तदा ककारसहितः अयम् इदं शब्दः भवति। तर्हि ककाररहितस्य इदं शब्दस्य पुल्लिङ्गे ककारसहितस्य च इदं शब्दस्य पुल्लिङ्गे रूपेषु क्व भेदः भवति इति अस्मिन् विषये तत्र पठितम्। तत्र अयकम् इमकौ इमके इमकम् इमकौ इमकान् इमकेन इमकाभ्याम् इत्यादीनि रूपाणि अस्माभिः दृष्टानि। ततः तत्र अन्वादेशे इदं शब्दस्य अश् इति आदेशविधायकं सूत्रम् अश् इति आदेशस्य विधायकं सूत्रम् अस्माभिः पठितम्। इदमोऽन्वादेशेषनुदात्तस्तृतीयादौ इति। तत्र उक्तं यत् अन्वादेशविषयस्य इदमः अनुदात्तः आदेशः स्यात् तृतीयादौ। तत्र व्याख्यात्रा उदाहरणम् अस्माकं कृते प्रदत्तम्। आशास्ते यं यजमानोऽसौ आयुराशास्ते इति प्रस्तुत्य तदस्मै देवाराधन्ताम् इत्युदाहरणम्। प्रकृतवाक्ये अस्मै इति उदाहरणं भवति। तत्र अश्ग्रहणस्य तु प्रयोजनं भवति। अश्ग्रहणं विना अपि केवलेन अनुदात्तविधानेन एव अस्मै इत्यादिषु अनुदात्तसिद्धिः अथवा सर्वोदात्तसिद्धिः भवति इति एतावता एव अश्ग्रहणं न कर्तव्यम् इति तु वक्तुं न शक्यते। तत्र उक्तम् अश्ग्रहणं साकच्कार्थम् इति। इमकाभ्यां रात्रिरधीता अहो आभ्याम् अहरप्यधीतम् इत्यत्र आभ्याम् इत्यत्र अन्वादेशे सति इमकाभ्याम् इति यथा न श्रूयेत तदर्थम् अश् इति आदेशः अपेक्षितः एव। नाम अकचपक्षे अपि तत्र आभ्याम् इत्येव श्रूयेत अन्वादेशे च सति। इमकाभ्याम् इति न श्रूयेत तदर्थम् अश् ग्रहणं कृतम्। कृते तु अश् ग्रहणे अकच सहितस्यापि तत्र इदकम् इति शब्दस्य तत्र अशादेशे सति आभ्याम् इत्येव प्रयोगः भवति। अन्यथा इमकाभ्याम् इति अनिष्टं रूपं लभ्यते स्म अन्वादेशपक्षे अकचः च पक्षे सति अकची च इति तस्य प्रयोजनं दृष्टं। ततः परम् अन्वादेशे एनादेशविधायकं
एतावता नाम प्रथमसूत्रेण प्रकृते तत्र अशादेशः पठितः। इदानीम् एनादेशविधायकं सूत्रम् अस्माभिः अग्रे पठितं पठ्यमानं च तत्र वर्तते, विचाराः तत्र क्रियमाणाः वर्तन्ते। सूत्रं पठितं द्वितीयाटौ स्वेनः इति। सूत्रस्य अर्थः दृष्टः। द्वितीयायां टौसोश्च परतः इदमेतदोः एनादेशः स्यात् अन्वादेशे। एतच्छब्दसम्बन्धीनि उदाहरणानि तु यथाक्रमम् अग्रे उपस्थितानि भविष्यन्ति। सद्यस्तावत् इदम् इति शब्दम् आदाय वयं विचारं कुर्वन्तः स्मः, यस्य च विषये प्रकृते उदाहरणानि प्रदत्तानि वर्तन्ते। एवं सूत्रार्थम् उक्त्वा तत्र को नाम अन्वादेशः इति मूले एव स्पष्टीकरणं कृतम्। किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरं विधातुं पुनरुपादानम् अन्वादेशः इति। किञ्चित् कार्यं कर्तुं गृहीतस्य, उपात्तस्य अर्थात् गृहीतस्य, विधातुम् अर्थात् अपूर्वं बोधयितुं, यदेतावता न बोधितं वर्तते तद् बोधयितुं। कार्यान्तरं विधातुं नाम कार्यान्तरस्य बोधनाय अथवा कथनाय। पुनरुपादानं नाम तस्य पुनः ग्रहणं, यः किञ्चित् एकं कार्यं कर्तुं गृहीतः आसीत् अथवा यस्य ग्रहणं कृतम् आसीत्, अन्वादेशः उच्यते इति। अन्वादेशविषये अत्र स्पष्टतया उक्तम्। तत्रैव उदाहरणमपि अस्माभिः अवलोक्यमानम् आसीत्। अनेन व्याकरणम् अधीतम्, एनं छन्दोऽध्यापय। कश्चन गुरुकुलाधीशः गुरुकुलस्य आचार्यं कथयति, अनेन व्याकरणं तु अधीतं, सम्यक्। एतावता अत्र व्याकरण अध्ययनकार्यं कर्तुम् अथवा विधातुम् अथवा बोधयितुम् उपात्तस्य कश्चन तत्र गृहीतः वर्तते। कः? अयं कश्चन देवदत्तादिः। ततः एनं छन्दोऽध्यापय, ततः कार्यान्तरं विधातुं नाम कार्यान्तरं तत्र बोधनमाध्यमेन विधातुम् अथवा बोधयितुं, विधातुम् इत्यस्य अपूर्वं बोधयितुम् इत्यर्थः उक्तः वर्तते व्याख्यायाम्। पुनः उपादानं, पुनः तस्य ग्रहणम्, आगच्छ पाठयामि अथवा स्वीकुरु एतं पाठय इति गुरुकुलाधीशः कथयन् अस्ति। तर्हि सः एव अस्ति यस्य एकवारं व्याकरणस्य पठनाय उपादानं कृतं पश्चात् इदानीं तस्य छन्दसाम् अध्यापनाय उपादानम् अर्थात् ग्रहणं क्रियमाणं वर्तते, शिष्यत्वेन वा छात्रत्वेन वा। अतः अत्र अन्वादेशः गम्यते। अतः अन्वादेशप्रसङ्गे प्रकृते इदम् इति शब्दस्य एन इति आदेशो भवति। अतः द्वितीयाविभक्तेः एकवचने एन अम्, एन अम् इति एनम् इति तत्र रूपं सिद्धं भवति इति। एतावान् विषयः अस्माभिः गते पाठे तत्र पठितः। तत्रापि
नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। द्वितीयायामित्यादिना अन्वादेशशब्दं व्याचष्टे किञ्चिदिति विधातुमिति अपूर्वं बोधयितुमित्यर्थः। अन्वादेशम् उदाहृत्य दर्शयति यथेति उदाहरणप्रदर्शने यथा शब्दः इति। इतः अग्रे अस्माभिः अधुना पठनीयं वर्तते। आदौ मूलं पश्यामः। मूले अन्यदपि एकम् उदाहरणं दत्तं वर्तते। अनयोः पवित्रं कुलम् एनयोः प्रभूतं स्वम्। कश्चन कञ्चन बोधयन्नस्ति अथवा कथयन्नस्ति, ज्ञापयन्नस्ति। तत्र बोधनाय इमौ यौ द्वौ वर्तेते, तयोः उपादानं कृतं वर्तते, नाम ग्रहणं कृतं वर्तते तयोः विषये बोधनाय। किम्? अनयोः पवित्रं कुलम्, एतौ इमौ यौ द्वौ वर्तेते, अनयोः कुलं पवित्रम् अस्ति। एनयोः प्रभूतं स्वं, पुनः किञ्चित् कार्यं विधातुम्, अर्थात् तयोः विषये पुनः कथयितुं। तत्र तयोः द्वयोः उपादानं कृतम्, अर्थात् ग्रहणं कृतम्। अतः तत्र अन्वादेशः गम्यते। अतः अन्वादेशे पुनः तत्र इदं शब्दः यदा द्वितीयपर्याये प्रयुज्यमानः वर्तते वाक्ये, तदा तस्य एन इति आदेशः भवति। सम्यक्? कदा? द्वितीयायां टौसोश्च परतः। तर्हि प्रकृते ओसि परतः इदम् उदाहरणं भवति। पश्यन्तु, इदं शब्दात् ओस् यदा परतः भवति वाक्ये एनयोः इति दृश्यते किल, अन्वादेशोऽपि वर्तते। अतः अस्य इदम् इति शब्दस्य स्थाने एन इति आदेशो भवति। अतः एन ओस्, एनयोस्, सम्यक् इति रूपं तत्र सिद्धं भवति। द्वितीयाविभक्तेः एकवचनस्य इदानीं क्रमशः रूपाणि कथयन्नस्ति। एनम्, एनौ, एनान्, एनेन, एनयोः, अर्थात् एनं द्वितीयाविभक्तेः एकवचने परतः अयम् आदेशः क्वचित् अन्वादेशप्रसङ्गे। एनौ अयम् अपि द्वितीयाविभक्तेः द्विवचने तत्र एनादेशः इदं शब्दस्य एनौ इति कथनाय। एनान् अयञ्चापि तत्र शसि परतः इदं शब्दस्य एन इति आदेशः, एनान् इति। यथा वाक्यद्वयम् अथवा प्रथमं वाक्यं पूर्वं दृष्टं, तत्र द्विवचनं प्रयुञ्ज्महे चेत् तत्र उदाहरणं सिद्धं भवति। आभ्यां व्याकरणम् अधीतम्, एनौ छन्दोऽध्यापय। आभ्यां एभिः व्याकरणम् अधीतम्, एनान् छन्दोऽध्यापय। अपि च अन्यानि अपि वाक्यानि अत्र चिन्तयितुं शक्नुमः। यथा अनेन स्नानं कृतम्, एनं भोजय। पिता, कस्यचित् पिता तस्य मातरं कथयितुं शक्नोति, एनं भोजय। तत्र आभ्यां चलनचित्रं दृष्टम्, अधुना एनौ क्रीडय। इदानीं क्रीडां कारय। एनयोः। एवं रीत्या अन्यानि अपि तत्र वाक्यानि निर्मातुं शक्नुमः। टायां परतः एनेन इत्युक्तम्, ओसि परतः एनयोः इति च उदाहरणं मूले प्रदत्तम्। इमानि उदाहरणानि अस्य सूत्रस्य वर्तन्ते।
किञ्च अनयोः द्वयोः सूत्रयोः मध्ये एतदस्त्रतसोऽस्त्रतसौ इति एकं सूत्रं यद्वर्तते तत्र तद्धितप्रत्यययोः त्रस् तत्र त्रतसोः त्रल् अपि च तस् सप्तम्यास्त्रल् पञ्चम्यास्तसिल् इत्यनयोः प्रत्यययोः तत्र प्रसङ्गः अस्ति। अतः तत्सूत्रं तयोः प्रत्यययोः पठनात् परं तद्धितेषु व्याख्यास्यते इति गतपाठे अपि उक्तम्, अधुनापि उच्यमानं वर्तते। अपि च एतेन विचारेण अस्माकं हलन्तपुल्लिङ्गप्रकरणस्यास्य 15 पाठस्य आरम्भः जातः वर्तते इत्यपि वयं स्मृत्वा पाठं पठन्तः स्मः। अस्तु, अग्रे कथयति व्याख्याता। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातम् इतं विद्यात् वाक्यस्मरणयोरगित् इति महाभाष्ये तत्र काचित् कारिका वर्तते। एषा च कारिका अस्माभिः तत्र निपात एका जना इति सूत्रपठनवेलायां तत्र व्याख्यायां पठिता भवन्तः स्मरेयुः। भाष्यस्य एषा कारिका भवति, भाष्ये लिखिता एषा कारिका भवति। तत्र आङ् यः वर्तते सः आरूपेण दृश्यते, श्रूयते प्रयोगेषु। तर्हि क्व एषः आङ् ङित् स्वीक्रियते, उपसर्ग प्रादिभूतः ङित् स्वीक्रियते। क्व च एषः अङित् स्वीक्रियते इति विवेकः अस्यां कारिकायां वर्तते। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातङ्गितं विद्यात् वाक्यस्मरणयोरङित्। तत्र कौमुद्यां मूले वाक्यस्मरणयोरङित् इति पङ्क्तिः निपात एका जनाङ् इत्यत्र अस्माभिः पठिता, भवन्तः स्मरेयुः। अतः अस्याः कारिकायाः वस्तुतः वयम् अर्थं जानीमः। तत्र निपात एका जनाङ् इत्यत्र पठनवेलायाम् अस्माभिः विस्तरेण एषा कारिका तत्र व्याख्यातापि। समीचीनम्। अग्रे तत्र उक्तम् इत्यत्र तु एनादेशो न, अत्र पश्यन्तु, अत्र एन दिशो इति जातं वर्तते। तद् किञ्चित् सम्यक् कर्तव्यं यदि भवतां टीकायां तथा वर्तते, यदि न तर्हि तु चिन्ता नास्ति। कथयति इत्यत्र तु एनादेशो न, नाम प्रकृते एनादेशस्तु न भवति। यतः पश्यन्तु, एतमातम् इति तत्र एतत् शब्दः वर्तते, इदं शब्दः न, एतत् शब्दः वर्तते। तर्हि कश्चन वदेत् प्रकृते अपि एनमातम् इदं विद्यात् इति कथनीयं खलु। यतः प्राक्तनपङ्क्तौ ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः इत्यत्र प्राक्तनपङ्क्तौ तस्य आङ्ः विषये एव खलु उच्यमानं वर्तते। प्राक्तनपङ्क्तौ आङ्ः विषये नाम तस्यैव अर्थाः उच्यमानाः वर्तन्ते। पुनः तस्य अर्थानां विषये द्वितीयायां पङ्क्तौ पुनः उपादानं क्रियमाणं वर्तते, किञ्चित् कार्यं विधातुम् अर्थात् बोधयितुम्। तर्हि कुतो वा न अत्रापि एतत् शब्दस्य स्थाने एनादेशः द्वितीयाटौ स्वेनः इत्यनेन भवेत्। एनमातङ्गितं विद्यात् इति भाष्यकारेण कुतो न उच्यते। अन्वादेशश्चेत् एनादेशेन भाव्यमेव इदं शब्दस्य स्थाने एतत् शब्दस्य च स्थाने।
एवं खलु। अन्वादेशप्रसङ्गः एव नास्ति, तदा तु मूलशब्दः एव प्रयोक्तव्यः भवति। अन्वादेशश्चेत् तर्हि तु येनादेशेन भाव्यमेव। तर्हि कथमत्र नोक्तम् इति चेत् उच्यते, नाम अत्र साधुत्वं कथमस्ति इति उच्यते। नाम इत्यत्र तु येनादेशो न कथयति, पूर्वार्धस्य यच्छब्दयोगेन, नाम श्लोकस्य पूर्वार्धं यद् वर्तते, ईषदर्थे क्रियायोगे मर्यादाविधौ च यः, तत्र यच्छब्दः प्रयुक्तः कः, यः इति कथयति, यच्छब्दयोगेन अनुवादत्वात्। अनुवादत्वात् इत्यत्र तकारः इति संज्ञकः भवति, नाम हल् हल् क्षन्तव्यः इति संज्ञकः इति न, हल् वर्णः भवति। तत्र लेखनदोषकारणात् मम पुस्तके न दृश्यमानः आसीत्, भवतां पुस्तके तु सम्यक् स्यात् पाठः। नाम पूर्वत्र यच्छब्दः अनुवादभूतः वर्तते, कस्य, आतः। एतमातम्, आतम् अर्थात् तत्र तप्रकरणं वर्तते। एतम् आकारं यः च ङिदपि भवति अङिदपि भवति, तस्य अनुवादभूतः एव सः वर्तते। एवं खलु। नाम तत्र पार्थक्येन पूर्वत्र एकवारम् आतम् इत्यस्य ग्रहणं न कृतं। यथा उपरि उदाहरणानि पश्यन्तु। अनेन व्याकरणम् अधीतम् एनं छन्दोऽध्यापय। तर्हि तत्र इदं शब्दः द्विः उपात्तः। किञ्चित् कार्यं कर्तुं, किञ्चित् कार्यं विधातुं सकृत् उपात्तः अर्थात् गृहीतः, पुनः कार्यान्तरं विधातुं तत्र उपादीयमानः वर्तते, गृह्यमाणः वर्तते। एवं खलु। अतः तादृशी स्थितिः अत्र नास्ति। अत्र तु यः, यच्छब्देन आतः अनुवादः एव उच्यते, नाम तस्य विशेषणत्वेन एव अत्र प्रयुज्यते। यदि सकृत् आत् पूर्वार्धे गृहीतः स्यात्, तदनन्तरम् उत्तरार्धे अपि अस्ति, तदा प्रकृते एतत् शब्दस्य स्थाने एनादेशः भवितुम् अर्हति स्म। अथवा एतद् इति यः शब्दः वर्तते, सः एतद् शब्दो वा पूर्वं गृहीतं स्यात्, पूर्वार्धे गृहीतः स्यात्, तथापि नास्ति। यथा उपरि अनेन व्याकरणमधीतम् एनं छन्दोऽध्यापय, तत्र इदं शब्दः पूर्वं गृहीतः, पश्चादपि वर्तते, अन्वादेशोऽपि वर्तते। तादृशी स्थितिः अत्र नास्ति। अत्र तु यच्छब्देन अनुवादः उच्यते, नाम तस्य विशेषणत्वेन स्थित्वा तत्र अर्थविवरणमात्रं क्रियते। अत्र इदं शब्दः आतः यद् विशेषणं वर्तते तत् पूर्वार्धेन गृहीतं वर्तते, उत्तरार्धे तु सकृत् गृहीतम्। अतः प्रकृते एनमातम् इति नोक्तम्, एतमातम् इत्युक्तम् इति भावः। अग्रे कथयति, किञ्चित् कार्यं विधातुम् उपात्तस्य इत्यत्र पूर्ववाक्ये यथा कथञ्चित् तदुपादानं विवक्षितं, न तु इदम् एव इत्याग्रहः इति भाष्ये स्पष्टम्। एवं खलु। किञ्चित् कार्यं विधातुम् उपात्तस्य इति यद् उच्यते तत्र मूले इत्यत्र पूर्ववाक्ये, नाम पूर्वत्र यतोहि अन्वादेशसन्दर्भे वाक्यद्वयं निश्चयेन भवत्येव। तत्र पूर्ववाक्यं यद् वर्तते, यथा अनेन व्याकरणम् अधीतम् इति पूर्ववाक्यं वर्तते, एनं छन्दोऽध्यापय इति उत्तरवाक्यं वर्तते, अनयोः पवित्रं कुलम् इति पूर्ववाक्यं वर्तते, अनयोः प्रभूतं स्वम् इति उत्तरवाक्यं वर्तते। वा न वा? कथयति, विधातुम् उपात्तस्य इत्यत्र च पूर्ववाक्ये यथा कथञ्चिदुपादानं विवक्षितम् इति।
नाम पूर्ववाक्ये तस्य उपादानं नाम ग्रहणं भवेदेव कथञ्चिद्वा भवेत्। नास्ति चेत् तत्र अन्वादेशाभावः, सदृशः अर्थः स्यात्, परन्तु एनादेशः न भविष्यति इति कथयति। न त्विदमेव इत्याग्रहः इति भाष्ये स्पष्टम्। कथञ्चित् तस्य अनुवादवशात् वा पूर्वस्मिन् वाक्ये तत्र सम्बन्धादिकं जायमानं वर्तते, तदेव इति न इति भाष्यकारेण तत्र स्पष्टीकरणं कृतं वर्तते इति मूले अनुक्तोऽपि विषयः अधिकस्पष्टतायै व्याख्यायां तत्र व्याख्यात्रा उक्तः। समीचीनम्। ततः इदानीं वयम् अग्रे किं कथयति व्याख्याता, कथयति इति मान्ताः, मूले अपि इति मान्ताः अर्थात् हलन्तेषु शब्देषु पुल्लिङ्गे तावत् मकारान्तं यावत् नाम मान्तान् शब्दान् यावत् अस्माभिः विमर्शः कृतः, तर्हि हा याराल् हा यावारा या ज्ञान्ताः न सम्भवन्ति इति कृत्वा न व्याख्यातः। यद्यपि यथा अञ् इति प्रत्ययः भवति, इञ् इति प्रत्ययः भवति, तेषां ञ इञौ इञः अञ् अयौ अयः इत्यादीनि रूपाणि साधयितुं शक्यन्ते, तत्र विशेषः नास्ति इति कृत्वा ञकारान्ताः तावन्नोक्ताः। एवं किल। ततः ञ मकारः भवति अग्रिमः वर्णः अथवा अग्रिमं व्यञ्जनं प्रत्याहारसूत्रक्रमे। अतः तत्र मकारस्य तत्र स्थितिः अन्ते भवति येषाम् उदाहरणानाम् अथवा येषु उदाहरणेषु तानि उदाहरणानि इदानीम् अग्रे अस्माभिः अत्र पठनीयानि वर्तन्ते। नैव मान्ताः तु व्याख्यातः, क्षन्तव्यः, मान्ताः तु व्याख्यातः। अधुना ङान्ताः तत्र विशेषः नास्ति, अणान्तेषु क्वचित् विशेषः वर्तते, अतः अणान्ताः अधुना व्याख्यायमानाः वर्तन्ते। यथा कश्चन आदेशः वर्तते अङ्, सः ङान्तं वर्तते, सः ङान्तः वर्तते, तथा प्रत्ययादिषु ङकारान्तशब्दः दृश्यते। तर्हि तत्र अङ् अङौ अङः अङम् अङौ अङः एवं रीत्या रूपाणि भवन्ति, तत्र विशेषः नास्ति। अतः अग्रिमः शब्दः अधुना अत्र णान्तशब्दाः इदानीं गृहीताः वर्तन्ते, तदेव व्याख्याता कथयन् अस्ति। अथ णकारान्ताः निरूप्यन्ते, नाम णकारान्तानां शब्दानां निरूपणम् अधुना कुर्मः इति। तत्र सुगण इति शब्दः पठनीयः आदौ, तदनन्तरं सुगाण इति च शब्दः अस्माभिः अग्रे पठनीयः वर्तते। सम्यक्। तत्र व्याख्याता इङ्गितं करोति गणयतेर्विजिति। मूले पश्यन्तु, गणयतेर्विज् इति। गणयतेः नाम ष्टिपानिर्देशः कृतः वर्तते चुरादिगणे विद्यमानस्य गणधातोः। कथयति गणसङ्ख्याने इति चुरादिः अदन्तः। किमर्थमिदं सर्वम् आरब्धम्? अर्थात् णकारान्तः शब्दः कश्चन अस्माभिः साधनीयः वर्तते, आदौ तस्य विषये उच्यमानं वर्तते। कथयति गणसङ्ख्याने इति चुरादिः अदन्तः। सम्यक्। ततः सुपूर्वात् स्वार्थेणिच, नाम सु
पूर्वक सु इति उपसर्गपूर्वकत्वात् गणसङ्ख्यान इति धातोः स्वार्थे णिच् प्रत्ययः विधीयते। कः अयं स्वार्थनिच्? सत्यापवाशरूपवीणा दोलुश्लोकसेनालो मत्त्वचवर्म वर्णचूर्णचुरादिभ्यो णिच्। अत्र सूत्रे पठिताः सन्ति ये शब्दाः, चुरादिगणे च पठिताः सन्ति ये धातवः, तेभ्यः धातुभ्यः स्वार्थिकः णिच् प्रत्ययः भवति। यथा चुर् प्रथमः धातुः, तस्य णिचि सति चोरयति इति रूपं भवति। कोऽर्थः? चौर्यं करोति, न तु चौर्यं कारयति इति अर्थः। णिचं दृष्ट्वा तत्र सम्प्रेरणार्थः हेतुमति च इति अर्थः न ग्राह्यः। सः स्वार्थिकः णिच् वर्तते। तस्य धातोः स्वस्य यः अर्थः वर्तते तस्मिन् अर्थे सः णिच् भवति, स्वार्थिकः णिच्। एवं खलु? अतः तथा अत्र णिच् वर्तते। तर्हि का स्थितिः जाता? सु गण इ, अयम् अदन्तः धातुः अस्ति इत्यपि स्मर्तव्यम्। अकारः अन्ते अत्र वर्तते, तस्यापि भिन्नानि प्रयोजनानि सन्ति, यानि च तिङन्ताधिकारे स्फुटानि भविष्यन्ति। कथयति अग्रे, अल्लोपस्य स्थानिवत्वात्, नाम प्रकृते गण इत्यत्र यः अकारः वर्तते तस्य लोपः भवति, अतो लोपः इत्यनेन। का स्थितिः जायते? सु गण इ। कथयति अल्लोपस्य स्थानिवत्वात् नोपधायाः वृद्धिः, अर्थात् णिच् णित् वर्तते, अतः अत उपधायाः इत्यनेन गकारोत्तरवर्तीयः अकारः वर्तते, तस्य वृद्धिः नाम आवरणत्वेन तस्य आदेशः सम्प्राप्यमाणः आसीत्। तथा चेत् सुगाण इति भवति स्म, परन्तु प्रकृते अचः परस्मिन् पूर्वविधौ इत्यनेन अल्लोपः नाम अकारस्य स्थाने विहितः यः लोपः सः स्थानिवद्भावं प्राप्नोति। अल्लोपस्य स्थानिवत्वात् नोपधायाः वृद्धिः, तत्र उपधायाः वृद्धिः न भवति इति। सम्यक्। तर्हि एतावता किं लब्धम्? एतावता सुगणि इति लब्धं वर्तते। नाम शोभनरीत्या गणयति यः सः इति अर्थः अत्र अग्रे साधनीयः वर्तते। एतावता चुरादिण्यन्तः अस्माभिः अत्र धातुः एषः साधितः वर्तते। सम्यक्। कथयति तस्माद् विच्, णिजन्तस्य धातुसंज्ञा भवति। एवं खलु? सनाद्यन्ता धातवः, यतः णिच् अयं सनादिषु अपि अन्तर्भवति। समीचीनम्। अतः प्रकृते सुगणि इति यद् वर्तते तस्मात् स्वार्थण्यन्तात् धातोः कृत् प्रत्ययः विच् इति विधीयते। वयं जानीमः, अस्माभिः असकृत् श्रुतं वर्तते। धातोः प्रातिपदिकत्वस्य निर्माणं यदि कर्तव्यं तर्हि तत्र कृत् प्रत्ययः अपेक्षितः भवति। कृत् प्रत्ययाश्च कर्तरि भवन्ति, भावे भवन्ति, किञ्च कर्मणि अपि भवन्ति। सम्यक्। प्रकृते कर्तरि वर्तते। तस्माद् विच् कथयति अन्येभ्योपदृश्यते इति वचनात् णिलोपः इति। इदं वचनम् अग्रे पठिष्यते। एतेन णेर्लोपः भवति। का स्थितिः जाता? सुगण विच्, विचि इकारः इति संज्ञत्वा लुप्यते, चकारोऽपि लुप्यते, वकारः अवशिष्टः, तस्य कृते कथयति अग्रे अपृक्तलोपः, अर्थात् वेरपृक्तस्य। अपृक्तसंज्ञकः यदा व इति अवशिष्यते तस्यापि लोपः भवति। किमवशिष्टं? सुगण इति अवशिष्टम्। इदानीं सुगण इति प्रातिपदिकं लब्धं। कुतः? यतोहि
कृदन्तत्वम् अस्य वर्तते। विच् अत्र प्रत्ययलक्षणं समाश्रित्य तत्रैव अस्ति सः विच्। अतः कृदन्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण तत्र प्रातिपदिकसंज्ञा भवति। सम्यक्। अग्रे कथयति अपृक्तलोपः एतत् जातं ततः सुबुत्पत्तिः। इदानीं यदा तु अस्य तत्र प्रातिपदिकत्वं सम्पन्नं ततः अधुना सुबुत्पत्तिः भवितुम् अर्हत्येव। सुगण सु कथयति हल्यादिना लोपः हल्याभ्यो दीर्घात् सुतिस् पृक्तं हल् इत्यनेन लोपः भवति सोः लोपः भवति। सुगण इति रूपं भवति प्रथमाविभक्तेः एकवचने। तदेव मूले उक्तं गणयतेर्विच् सुगण इत्यस्य एतावान् आशयः भवति। द्विवचने तत्र सुगणौ इति च रूपं भवति। औ प्रत्ययः भवति तस्य औ प्रत्ययस्य स्थाने नैव औ प्रत्ययः सुगण इत्यनेन सह मेल्यते सुगणौ इति सिद्ध्यति तावदेव। सुगणः मूले उक्तं सुगणः कथयति इत्याद्यविकृतमेव नाम इत्यादीनि रूपाणि अविकृतान्येव सन्ति। तत्र सुगण इति मूलप्रातिपदिकं तथैव तिष्ठति। अग्रे तत्र प्रत्ययः योजनीयः तावदेव। तर्हि तत्र सम्बोधनं कथं हे सुगण हे सुगणौ हे सुगणः द्वितीया तत्र सुगणं सुगणौ सुगणः तृतीया सुगणा सुगणभ्यां सुगणभिः चतुर्थी सुगणे सुगणभ्यां सुगणभ्यः पञ्चमी सुगणः सुगणभ्यां सुगणभ्यः षष्ठी सुगणः सुगणोः सुगणां सप्तमी सुगणि सुगणोः बहुवचने कथयति विशेषं व्याख्याता पश्यन्तु। सुपि णोः कुकुटुक्षरी इति टुग्विकल्पः पश्यन्तु रूपत्रयं मूले दत्तं वर्तते खलु सुगण्ट्सु सुगण्ट्सु सुगणसु इति सुगणसु इत्यवस्थायां णोः कुकुटुक्षरी तर्हि णकारस्य टुगागमः अस्माभिः सन्धौ पठितः सः अत्र भवति। अतः प्रकृते णकारस्य टुगागमः भवति सुगणट् विकल्पेन भवति खलु। कथयति चयो द्वितीया शरिपौष्करसादेरिति वाच्यम् इति टस्य ठः पठितं पूर्वम्। अतः टकारस्य नाम टुगागमत्वेन लब्धः यः टकारः तस्य स्थाने ठकारः नाम तद्वर्गीयः द्वितीयः भवति। अतः सुगण्ठसु इति सिद्ध्यति। एवं खलु। ततः तत्र यस्मिन् पक्षे चयोः द्वितीया शरिपौष्करसादेरिति इति न भवति तत्र सुगण्टसु तदेव कथयति द्वितीयाभावे नाम चयो द्वितीया इति वार्तिकस्य अभावे सुगण्टसु तत्र सः टुक् तथैव श्रूयते। अग्रे कथयति टुगभावे रूपमाः यत्र टुगेव न भवति तत्र सुगण्सु इत्येव रूपम् सुगण्सु इति सम्यक्। अग्रे सुगणशब्दः तु दृष्टः अपरः सुगण इत्यपि शब्दो भवति एवं खलु। नाम तदेव शोभनतया यः गणनां करोति इत्यस्मिन् अर्थे एव कथयति गणधातोः अदन्तात् णिच् नाम स्वार्थिकः णिच् यथा सुगण इत्यत्र कृतः तद्वदेव अल्लोपः अर्थात् अधोलोपः इत्यनेन पूर्वदेव लोपः कथयति तस्य स्थानिवत्वात् नोपदः वृद्धिः नाम स्थानिवद्भावः भवति अतः उपदः वृद्धिर्न जायते। तस्मात् क्विप् ततः प्रकृते क्विप् भवति इति
समीचीनम्। णिलोपः क्विप् क्विप् अत्र कर्तृर्थे वर्तते। कथयति णिलोपः, णेर्लोपः भवति पूर्वदेव। किमवशिष्टं? नाम सुगणि एतावत्तु पूर्वदेव लब्धं खलु, तत्र णेर्लोपः। तत्र अनिडादौ आर्धधातुके परतः अथवा पूर्वमेव णेः लोपः यः उक्तः कः अन्येभ्योऽपि दृश्यते। णेरणिटि इत्यपि भवति, अन्येभ्योऽपि दृश्यते इत्यपि उक्तम्। अतः इत्यादिभिः विधिभिः तत्र णेर्लोपः अत्र अवगन्तव्यः। विस्तरेण णिलोपविषयस्तु अग्रे पठिष्यते। किमवशिष्टं? सुगण अप्रक्तलोपः नाम क्विप् इत्यत्रापि वकारः अवशिष्यते खलु। पकारस्तु इति संज्ञत्वात् गच्छति, इकारः अपि गच्छति, अवशिष्टः वकारः, तस्यापि वेरप्रक्तस्य इत्यनेन लोपः। किमवशिष्टं? सुगण कथयति अनुनासिकस्य कुज्झलोः क्ङिति इति एकं सूत्रं। तेन प्रकृते दीर्घो भवति। सुगण इत्यत्र अकारोत्तरवर्ती यः अकारः वर्तते तस्य दीर्घः भवति, सुगाण इति लभ्यते। तत्र अयं दीर्घः विचिपरतः कुतः न सम्पन्नः इति चेत्, नाम सुगण इत्यत्र इति चेत् तत्र निमित्तं नास्ति। अनुनासिकस्य कुज्झलोः क्वि इत्युक्तं, तत्र पश्यतु क्वि, क्विपि परतः दीर्घः भवति। एवं खलु, विच् तु क्वि नास्ति, अतः एतेन दीर्घः भवति, सुगाण इति रूपं भवति। सुगाणो सुगाणः इत्यादि अत्रापि रूपाणि पूर्वदेव। सुगाण सुगाणो सुगाणः, हे सुगाण हे सुगाणो हे सुगाणः, सुगाणं सुगाणो सुगाणः, सुगाण सुगाण्भ्यां सुगाण्भिः, सुगाणे सुगाण्भ्यां सुगाण्भ्यः, सुगाणः सुगाण्भ्यां सुगाण्भ्यः, सुगाणः सुगाणोः सुगाणां सप्तम्यां, सुगाणि सुगाणोः सुगाण्सु सुगाण्सु सुगांसु। मूले रूपत्रयं दत्तं वर्तते। सुगाण्सु सुगाण्सु सुगांसु नाम तदेव। णोः कुक्टुक्षरि चयो द्वितीयाक्षरि पौष्करसादेरिति वाच्यम् इति उभयोः वैकल्पिकत्वात् रूपत्रयं तत्र दृश्यते। सम्यक्। अग्रे कथयति व्याख्याता, न च दीर्घे कर्तव्ये णिलोपाल्लोपयोः स्थानिवत्वं शङ्क्यम् इति। नाम अनुनासिकस्य कुज्झलोक्ङिति इत्यनेन दीर्घः कर्तव्यः अस्ति। अतः प्रकृते णिलोप अल्लोपयोः णेर्लोपः कृतः, अपि च अल्लोपोऽपि कृतः, गण इत्यत्र अकारस्य लोपः कृतः, ततः पूर्वमणेः लोपः अपि कृतः। तयोः स्थानिवत्वं शङ्क्यं केन? अचः परस्मिन् पूर्वविधौ, परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। एतानि सर्वाणि अपि निमित्तानि अत्र वर्तन्ते। अचः परस्मिन् पूर्वविधौ इत्यस्य कृते यानि यान्यपेक्षितानि वर्तन्ते, तथापि अत्र स्थानिवत्वं न शङ्क्यं। कुतः? दीर्घविधौ तन्निषेधात्। न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घ अग्रे चश्चरविधिषु इति तत्र उच्यते। अतः दीर्घविधौ स्थानिवद्भावो न भवति, अतः सुगाण इति भवितुम् अर्हति। कथयति क्वौ विधिं प्रति तन्निषेधाच्च, क्वौ लुप्तन्न स्थानिवत् इति पूर्वम् अस्माभिः पठितम् अजन्ताधिकारे। अतः क्वौ परतः अपि स्थानिवद्भावस्य, क्वौ परतः स्थानिवद्भावस्य निषेधोऽपि उक्तः वर्तते। एवं प्रकारद्वयेन प्रकृतिनिषेधः, प्रकारद्वयेन प्रकृते स्थानिवद्भावस्य निषेधः उपलब्धो भवति। अतः सुगाण सम्यक्तया गणयति एतस्मिन् अर्थे सुगणसुगाण इति रूपद्वयं नितान्तं भवितुमर्हत्येव इति भावः। अग्रे कथयति इति णान्ताः
नाम एते णकारान्ताः शब्दाः इह सम्पन्नाः। अग्रे कथयति, मूलेपि उक्तम् इति णान्ताः। अग्रे कथयति, अथ नकारान्ता निरूप्यन्ते इति। अधुना नकारान्ताः ये सन्ति ये शब्दाः तेषां निरूपणं वयं कुर्मः। यमगणनम् अग्रिमः वर्णः तत्र नकारः वर्तते। अतः प्रसिद्धः शब्दः वर्तते राजन् इति। तद्विषये उच्यते। अथ राजन् शब्दे विशेषमाह इति। परत्वादिति मूले पश्यन्तु, परत्वादुपधादीर्घः। राजन् सु इति स्थितिः भवति, प्रथमाविभक्तेः एकवचनस्य प्रसङ्गः भवति। सम्यक् कथयति, हल्ङ्य नाम कः कस्मात् परत्वात् प्रकृते प्रवर्तते इति चेत् उक्तमेव, परत्वात् उपधादीर्घः। तत्र कथयति, हल्ङ्यादिलोपापेक्षया परत्वात् पूर्वमेव सर्वनामस्थाने च सम्बुद्धौ इति दीर्घः इति। नाम यदि परतः सु एव न स्थितः, हल्ङ्यायेन तस्य लोपः कृतः, तर्हि सर्वनामस्थाने च सम्बुद्धौ इत्यत्र सर्वनामस्थानपरकत्वाभावात् दीर्घः कथं स्यात् इत्युच्यते। कदाचित् परत्वात् पूर्वमेव सर्वनामस्थाने च सम्बुद्धौ इति दीर्घः, ततः हल्ङ्यादिलोपः इत्यर्थः। ततः हल्ङ्यादिलोपः प्रकृते प्रवर्तते। सम्यक्। यद्यपि सु इति लुप्तः चेदपि प्रत्ययलक्षणत्वेन तम् आश्रित्य तत्र सर्वनामस्थाने च सम्बुद्धौ इत्यस्य प्रवृत्तिः पश्चात् भवितुमर्हति, परन्तु न्याय्यः अयमेव प्रसङ्गः, नाम अयमेव क्रमः न्याय्यः। यतोहि परत्वं वर्तते सर्वनामस्थाने च सम्बुद्धौ, अतः लोपादपि पूर्वं कार्यं कर्तुं तस्य अवकाशः वर्तते। अतः आदौ दीर्घः भवति, उपधः दीर्घः भवति, तदनन्तरं लोपः प्रवर्तते। तदेव कथयति, ततः हल्ङ्यादिलोपः इत्यर्थः। तर्हि का स्थितिः लभ्यते? राजन् इत्यत्र उपधः अकारः, अतः राजानस्, तदनन्तरं हल्ङ्यादिलोपः, राजा न इति सिद्ध्यति। नाम हल्ङ्यादि लोपद्वारा तत्र स्वरलोपः भवति, अतः राजान् इति तत्र लभ्यते। सम्यक्। अग्रे कथयति, न च इत्यतः पश्यन्तु, न च विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषा एव अस्ति, अस्माभिः पुनः पुनः श्रुता वर्तते, वयं जानीमः, अर्थश्च सरलः वर्तते। अत्र तुल्यबलविरोधे सति इदानीम् उभयोः तुल्यबलविरोधः प्रवृत्तः खलु, मया परिवर्तितव्यं मया परिवर्तितव्यम्। एकस्मिन्नेव उदाहरणे एकत्र एव उभयोः स्थानं वर्तते, अतः मया आदौ परिवर्तितव्यं मया आदौ परिवर्तितव्यम् इति चेत् तत्र परत्वात् हल्ङ्यादिलोपः बाधितो भवति। तर्हि तत्र विप्रतिषेधे यद्बाधितं तद्बाधितमेव, तत् पुनः कार्यं न करोति तत्र। इति चेत् हल्ङ्यादिलोपः बाधितश्चेत् बाधितः, पुनः तस्य प्रवृत्तिः भवितुं नार्हति। तथा चेत् राजानस् तत्र सकारस्य श्रवणं स्यात्, रूपं तु किम् अपेक्षितं, राजा इति अपेक्षितम्। कथयति, इति न्यायात् कथमिह हल्ङ्यादिलोपः इति वाच्यं, कुतः? तत्र इतोपि एकः न्यायः अस्ति, किं? पुनः प्रसङ्गविज्ञानात् सिद्धम् इति विप्रतिषेधे यद्बाधितम् इत्यस्य असार्वत्रिकत्वात् इति भावः। नाम इदमेकं वचनं, किं? पुनः प्रसङ्गविज्ञानात् सिद्धम्। नाम यदि तस्य बाधितस्य
तस्मिन् प्रसङ्गे पुनः नाम तत्र तस्मिन् उदाहरणे पुनः प्रसङ्गस्य विज्ञानं जायमानं भवति। विशिष्टं ज्ञानं विज्ञानं नाम अत्र प्रवृत्तिः विशिष्टं ज्ञानं किं च अस्ति। अत्र प्रवृत्तिः अस्य प्रवृत्त्यै अवकाशः वर्तते। अस्य प्रवृत्तेः परम् इदं यद्वर्तते उदाहरणं तस्य सिद्धिः च जायते। नाम अपेक्षितं लक्ष्यं सेत्स्यति, अनिष्टता कापि नास्ति। एतादृशप्रसङ्गस्य विज्ञानं यत्र जातं वर्तते ततः तस्य पुनः प्राप्तिः अथवा सिद्धिः भवति। इदमपि परिभाषावचनमेव वर्तते, भाष्यादिषु सम्मतं वचनं वर्तते। कथयति इति विप्रतिषेधे यद्बाधितम्, अर्थात् विप्रतिषेधे यद्बाधितं तद्बाधितमेव इत्यस्य असार्वत्रिकत्वात् इति भावः। नाम तस्य सार्वत्रिकत्वं नास्ति। लक्ष्यानुरोधेन क्वचित् प्रवर्तते क्वचिन्न प्रवर्तते। लक्ष्यानुरोधेन एव सः यस्य बाधं करोति तस्य सर्वात्मना बाधमेव करोति, तस्य पुनः उत्पत्तिर्न भवत्येव। लक्ष्यानुरोधेन पुनः प्रसङ्गविज्ञानात् तत्र पुनः तस्य प्रवृत्तिः भवति इति वर्तते। विशेषस्तु उद्ग्रन्थे एतत् परिभाषाविषये उच्यते परिभाष्यन् शेखरादिषु। महाभाष्ये तु सर्वादौ उच्यते। सम्यक्। इति तर्हि प्रकृते अग्रे कथ्यते न लोप इति मूले उक्तं खलु ततो न लोपः। यतः सोर्लोपानन्तरं राजन् क्षन्तव्य राजान् इति खलु स्थितिः लब्धा। न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवति। तदेव अग्रे कथयन् अस्ति व्याख्याता। न लोपः प्रातिपदिकान्तस्य इति नकारस्य लोपः इत्यर्थः। एवं खलु। तर्हि प्रकृते प्रथमाविभक्तेः एकवचने इदं रूपं सिद्धं भवति राजा इति। द्विवचने बहुवचने अपि रूपाणि अत्र द्रक्ष्यन्ते, परन्तु ततः पूर्वं सम्बोधने अत्र काचित् विशिष्टा चर्चा वर्तते। सम्बोधन एकवचने, अतः तां चर्चाम् आदौ कृत्वा ततः परम् अन्यानि अपि रूपाणि कथयिष्यति ग्रन्थकारः। मूले एव तानि स्पष्टीभविष्यन्ति, अग्रे च तत्र स्पष्टीकरणं भविष्यति। प्रकृते अधुना तावत् अत्र सम्बोधने काचित् चर्चा। कथयति व्याख्याता हे राजन्स् इति स्थिते हल्ङ्यादिना सुलोपे सति, हल्ङ्यादिना सोर्लोपः क्रियते, पदान्तत्वात् प्रातिपदिकान्तत्वात् च लोपे प्राप्ते। अर्थात् न लोपः प्रातिपदिकान्तस्य इत्यस्य सम्बोधने अपि सम्प्राप्तिर्जायते खलु, वा न वा? यतोहि तत्र अस्य सर्वाणि अपि निमित्तानि अत्र वर्तन्ते। न लोपः प्रातिपदिकान्तस्य इत्यस्य कृते तस्य नकारान्तस्य पदत्वमपि अपेक्षितं, प्रातिपदिकत्वमपि अपेक्षितं। तत् उभयमपि प्रकृते वर्तते। सुप्रत्यये परतः तस्य पदत्वम् अपि वर्तते एव। लुप्तः सु चेदपि प्रत्ययलक्षणत्वेन प्रातिपदिकं तु राजन्नित्येव वर्तते। अतः उभयोः लाभे अत्र न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्त्या हे राजा इति अनिष्टं रूपं स्यात्, परन्तु सम्बोधने तावत् अस्माकं रूपम् अपेक्षितं हे राजन् इति। तर्हि कथम् अत्र राजन् इत्यत्र विद्यमानः यः नकारः तस्मात् नकारात् रक्षिताः स्याम, किमपि वचनं तादृशं कर्तव्यम्। अतः तादृशं वचनम् अत्र अग्रे क्रियमाणमेव वर्तते। तच्च एवं
न ङीसम्बुद्ध्योः इत्यस्ति सूत्रम् अग्रे। तत्र अष्टमाध्यायस्य द्वितीयपादस्य अष्टमम् इदं सूत्रं भवति। सूत्रे प्रथमं पदं भवति न इति, तद् अव्ययभूतं भवति। ङीसम्बुद्ध्योः इति च तत्र सप्तमी विभक्तेः द्विवचनान्तं रूपं भवति। ङिश्च सम्बुद्धिश्च ङिसम्बुद्धि तयोः ङिसम्बुद्ध्योः एवं। किं किमत्र अनुवर्तते कथयति व्याख्याता। न लोपः प्रातिपदिकान्तस्य इत्यतः न लोपः इत्यनुवर्तते। तत्र नेति लुप्तषष्ठीकं, न लोपः प्रातिपदिकान्तस्य इत्यत्र न इति लुप्तषष्ठीकं भवति इति पूर्वमुक्तं वर्तते। तदाह नस्येत्यादिना मूले पश्यन्तु, नस्य लोपः न स्यात्। ङौ सम्बुद्धौ च, नाम ङि सप्तमी विभक्तेः एकवचनं ङि इति यदा परतः भवति तदा सम्बुद्धिः, एकवचनं सम्बुद्धिः इत्यनेन सम्बोधने सु इत्यस्य सम्बुद्धिः इति संज्ञा क्रियते इति विषयः अस्माभिः ज्ञायते, पूर्वं पठितः। अतः ङि प्रत्ययः यदा परतः भवति, सम्बुद्धिसंज्ञकश्च यदा प्रत्ययः परतः भवति, तदा नकारस्य लोपः न भवति। न लोपः प्रातिपदिकान्तस्य इत्यस्य सूत्रस्य क्षेत्रस्य सङ्कोचः अयं। सम्यक् कथयति हे राजन् इति, अतः न लोपात् रक्षिताः वयं हे राजन् इति रूपं सिद्धं भवति। सम्यक् हे राजन् इति तु रूपं सिद्धं, परन्तु इदानीं तत्र नङिसम्बुद्ध्योः इति सूत्रस्य अन्यः यः विशेषः भवति सः विशेषः अपि अत्र अस्ति उच्यमानः ग्रन्थकारेण। सम्यक् व्याख्याता कथयति। ततः पूर्वं, नाम ङिसम्बुद्ध्योः इत्यतः पूर्वं कथयन् अस्ति, सर्वनामस्थाने चासम्बुद्धौ इति दीर्घस्तु न। कुतः कथयति, असम्बुद्धावित्युक्तेः सर्वनामस्थाने च असम्बुद्धौ इत्युक्तम् अस्ति। तत्र सम्बुद्धिः परतः न, अतः प्रकृतेस्तु सम्बुद्धेः प्रसङ्गः अस्ति एव, अतः अत्र उपधः दीर्घः अपि न भवति। अतः हे राजन् इदमेव अत्र उदाहरणं भवति। अग्रे कथयति, नन्वत्र ङिग्रहणं व्यर्थम्। नाम ङि इति यद् गृहीतं वर्तते प्रकृते तद् व्यर्थं वर्तते, तस्य प्रयोजनं यत्किमपि नास्ति। एवं खलु। कुतः, नाम अयं पूर्वपक्षः इतः आरब्धः वर्तते। कथयति, राजनि इत्यत्र भत्वात् पदत्वाभावात् न लोपस्य अप्रसक्तेः। राजन् ङि सप्तमी विभक्तेः एकवचनं। कथयति, भत्वात्, भत्वम् अस्ति एव, यतः अजादिविभक्तिः परतः वर्तते, यचिभम् इति प्रवर्तते। पदत्वाभावात्, नाम भत्वेन पदत्वस्य बाधः क्रियते इति वयं जानीमः। न लोपस्य अप्रसक्तेः, तर्हि पदत्वमेव नास्ति, तर्हि न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्तिरपि तत्र न भवति इत्यतः आह। अतः कथयति, किं कथयति, नाम ङिग्रहणस्य प्रयोजनं कथयति। तत् किं प्रयोजनं वर्तते, तत्र कश्च विशेषः वर्तते, तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अस्माभिः अत्रैव उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुंलिङ्गप्रकरणस्यास्य अस्माकं क्रमे एष 15 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।